भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रज्ञः करुणो विराट स्मं श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्धः सिद्धसेविता कंकालकालशमन कालकाष्ठोतनकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अभीरो भैरवो नाथो भूतावो योगिने पतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशः कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः अष्टाधार षडाधार सर्पयुक्तशिखे सखः भूधरो भूतनाधीरो भूतरः भूतनात्मजः कंकालधारिमण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बलिभुगान् बलभोगान् बालो अबालपराक्रमः सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कामिनी कलानिधि कान्द कामिनी वशकृद्वशी जगद्रक्षाकरो तन्तो मायामन्त्रोषधीमयः सर्वसिद्धिप्रदो वैद्य प्रभा विष्णुरतिवहे बम्बटुकाय नमो नमः। भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रज्ञः करुणो विराट स्मं श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्धः सिद्धसेविता कंकालकालशमन कालकाष्ठोतनकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अभीरो भैरवो नाथो भूतावो योगिने पतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशः कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः अष्टाधार षडाधार सर्पयुक्तशिखे सखः भूधरो भूतनाधीरो भूतरः भूतनात्मजः कंकालधारिमण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बलिभुगान् बलभोगान् बालो अबालपराक्रमः सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कामिनी कलानिधि कान्द कामिनी वशकृद्वशी
जं जगद्रक्षाकरोऽन्तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहे बं बटुकाय नमो नमः। भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रज्यः कर्णो विराट स्मं श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्ध सिद्धतः सिद्धसेविता कंकालकालशमन कालकाष्ठोतनकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अभीरो भैरवो नाथो भूतावो योगिनीपतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशो कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः अष्टाधार षडाधार सर्पयुक्तशिखी सखः भूधरो भूधनाधीरो भूतरः भूतनात्मजः कंकालधारिमण्डे च नागयज्ञोपवीतवान् जं जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बं बलिभुगान् बलभोगान् बालो अबालपराक्रमः सं सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कामिनी कलानिधि कान्द कामिनी वशकृद्वशी जं जगद्रक्षाकरोऽन्तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहे बं बटुकाय नमो नमः। भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रज्यः कर्णो विराट स्मं श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्ध सिद्धतः सिद्धसेविता कंकालकालशमन कालकाष्ठोतनकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अभीरो भैरवो नाथो भूतावो योगिनीपतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशो कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः अष्टाधार षडाधार सर्पयुक्तशिखी सखः भूधरो भूधनाधीरो भूतरः भूतनात्मजः कंकालधारिमण्डे च नागयज्ञोपवीतवान् जं जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः
बं बलिभुगान् बलभोगान् बालो अबालपराक्रमः सं सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कं कामिनी कलानिधि कान्द कामिनी वशकृद्वशी जं जगद्रक्षाकरो तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहि बं बटुकाय नमो नमः। भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रस्य कर्णो विराट स्मं श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्ध सिद्धतः सिद्धसेविता कं कंकालकालशमन कालकाष्ठोतनकविः त्रिं त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शुं शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अं अभीरो भैरवो नाथो भूतावो योगिनीपतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशो कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिं त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिं त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूं भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूं धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रं प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः हम अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः हम अष्टाधार षडाधार सर्पयुक्तशिखे सखः भूं भूधरो भूधनाधीरो भूतरः भूतनात्मजः कं कंकालधारिमुण्डे च नागयज्ञोपवीतवान् जं जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुं शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बं बलिभुगान् बलभोगान् बालो अबालपराक्रमः सं सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कं कामिनी कलानिधि कान्द कामिनी वशकृद्वशी जं जगद्रक्षाकरो तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहि बं बटुकाय नमो नमः। भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रस्य कर्णो विराट स्मं श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्ध सिद्धतः सिद्धसेविता कं कंकालकालशमन कालकाष्ठोतनकविः त्रिं त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शुं शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अं अभीरो भैरवो नाथो भूतावो योगिनीपतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशो कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिं त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिं त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूं भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूं धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रं प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः हम अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः हम अष्टाधार षडाधार सर्पयुक्तशिखे सखः भूं भूधरो भूधनाधीरो भूतरः भूतनात्मजः
कं कंकालधारिमण्डे च नागयज्ञोपवीतवान् जं जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुं शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बं बलिभुगान् बलभोगान् बालो अबालपराक्रमः सं सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कं कामिनी कलानिधि कान्द कामिनी वशकृद्वशी जं जगद्रक्षाकरोऽन्तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहि बं बटुकाय नमो नमः भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रस्य कर्णो विराट स्मन् श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्ध सिद्धतः सिद्धसेविता कं कंकालकालशमन कालकाष्ठोतनकविः त्रिं त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शुं शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अभीरो भैरवो नाथो भूतावो योगिने पतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशः कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिं त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिं त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूं भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूं धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रं प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः अष्टाधार षडाधार सर्पयुक्तशिखे सखः भूं भूधरो भूतनाधीरो भूतरः भूतनात्मजः कं कंकालधारिमण्डे च नागयज्ञोपवीतवान् जं जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुं शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बं बलिभुगान् बलभोगान् बालो अबालपराक्रमः सं सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कं कामिनी कलानिधि कान्द कामिनी वशकृद्वशी जं जगद्रक्षाकरोऽन्तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहि बं बटुकाय नमो नमः भं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षं क्षेत्रस्य क्षेत्रपालस्य क्षेत्रस्य कर्णो विराट स्मन् श्मशानवासे मार्षाणिं खरपारापि स्मरान्तकः रं रक्तापपाणपसिद्ध सिद्धतः सिद्धसेविता कं कंकालकालशमन कालकाष्ठोतनकविः त्रिं त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शुं शूलपाणिं खड्गपाणिं कंकाले धूम्रचूर्णः अभीरो भैरवो नाथो भूतावो योगिने पतिः धं धनदो धनारारे धनवान् प्रतिभावनान् नं नागहारो नागपाशो व्योमकेशः कपालभृत कंककाल कपालमाले च कमनीयकलानिधिः त्रिं त्रिलोचनो ज्वले नेत्र त्रिकेणे त्रिलोकोपकः त्रिं त्रिनेत्रतन्मयो डिञ्झशान्त कान्ते जनप्रियः बम्बटुको बहुवेशश्च खट्वाङ्ग वरधारकः भूं भूताध्यक्षपशुपते भिक्षुकः परिचारकः धूं धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रं प्रशान्तशान्तिदः शुद्ध शङ्करः प्रियबान्धवः
हम अष्टमूर्तिनिदेशश्च ज्ञानचक्षुतमोमयः हम अष्टाधारषडाधार सर्पयुक्तशिखे सखः भूं भूधरो भूतनाधीरो भूतरः भूतनात्मजः कं कंकालधारिमुण्डे च नागयज्ञोपवीतवान् जं जृम्भणो मोहनस्तम्भे मारणक्षोभनस्तथा शुं शुद्धं नीलाञ्जनप्राख्यो दैत्याः मुण्डभूषितः बं बलिभुगान् बलभोगान् बालो अबालपराक्रमः सं सर्वपत्तारणो दुर्गो दुष्टभूता विशेषतः कं कामिनी कलानिधि कान्द कामिनी वशकृद्वशे जं जगद्रक्षाकरोऽन्तन्तो मायामन्त्रोषधीमयः सं सर्वसिद्धिप्रदो वैद्य प्रभाविष्णुरतिवहे बं बटुकाय नमो नमः।